अथ श्री शारदा भुजङ्गप्रयाताष्टकम् सुवक्षोजकुम्भां सुधापूर्णकुम्भां प्रसादावलम्बां प्रपुण्यावलम्बां सदा सेन्दुबिम्बां सदा नोष्टबिम्बां भजे शारदाम्बाम् अजस्रं मदम्बाम् कटाक्षे दयाद्रो करे ज्ञानमुद्रां कलाभिर्विनिद्रां कलापैः सुभद्रां पुरस्त्रीमिनिद्रां पुरस्तुङ्गभद्रां भजे शारदाम्बाम् अजस्रं मदम्बाम् ललामाङ्कपालां लसत्कानलोलां स्वभक्तैकपालां यशस्वीकपोलां करे त्वक्षमालां कनकरत्नलोलां भजे शारदाम्बाम् अजस्रं मदम्बाम् सुसीमन्तवेणीं त्रिशानिर्जितैणीं रमत्कीरवाणीं नमद्वज्रपाणीं सुधामन्तरास्यां मुदा चिन्त्यवेणीं भजे शारदाम्बाम् अजस्रं मदम्बाम् सुशान्तां सुदेहां दृगन्ते कचान्तां लसत्सल्लताङ्गीमनन्तामचिन्त्यां स्मरेतापसैसङ्गपूर्वस्थितां तां भजे शारदाम्बाम् अजस्रं मदम्बाम् पुरङ्गे तुरङ्गे मृगेन्द्रे खगेन्द्रे मराले मदेवे महोक्षेऽधिरूढां महत्यां नवम्यां सदा सामरूपां भजे शारदाम्बाम् अजस्रं मदम्बाम् ज्वलत्कान्तिवह्निं जगन्मोहनाङ्गीं भजे मानसाम्भोजशुभ्रान्तभृङ्गीं निजस्तोत्रसङ्गीतनृत्यप्रभाङ्गीं भजे शारदाम्बाम् अजस्रं मदम्बाम् भवाम्भोजनेत्राजसम्पूज्यमानां लसन्मन्दहासप्रभावक्रचिह्नां चलच्चञ्चलाचारुताटङ्ककर्णो भजे शारदाम्बाम् अजस्रं मदम्बाम् भजे शारदाम्बाम् अजस्रं मदम्बाम् इति श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतः कृतौ श्रीशारदा भुजङ्गप्रयाताष्टकं सम्पूर्णम्।